નમસ્કાર મિત્રો, યુટ્યુબ ચેનલ નિકેશ પટેલ એજ્યુકેશનમાં સ્વાગત છે। જો મિત્રો તમે ચેનલ પર નવા હો તો ચેનલને સબસ્ક્રાઈબ કરો અને બેલ આઇકન પર ક્લિક કરો, જેથી નવા આવનારા વિડીયોની માહિતી તમને મળતી રહે। પ્રશ્ન 5 નીચે આપેલા પ્રશ્નોના ઉત્તર સંસ્કૃતમાં લખો। 5 પ્રશ્નો પૂછાશે અને 10 ગુણના। પહેલો પ્રશ્ન છે કહ પરપાદેન ગચ્છતિ, તો એનો જવાબ થશે પાદરક્ષક પરપાદેન ગચ્છતિ। 2 નંબર का स्त्री देव विवर्जिता अस्ति, तो जवाब है छोटी का देव विवर्जिता अस्ति। 3 नंबर चेतना भावेशम कथम सत्करोति, तो जवाब है चेतना भावेशम नमस्कार शब्देन सर्व कुशलम वा इति प्रश्नेन च सत्करोति। 4 नंबर चेतना भावेश विषय किम वदति, तो जवाब है चेतना भोजन विषय वदति यत् भोजनम सिद्धम एव अस्ति। 5 नंबर देवस्य सहायतां कः लभते, तो जवाब है यस्मिन् उद्यमः साहस्यं धैर्य बुद्धि शक्ति पराक्रम च वर्तन्ते स पुरुष देवस्य सहायतां लभते। 6 नंबर के जना विनम्रा भवन्ति, तो आ जवाब है गुणिनः जना विनम्रा भवन्ति। 7 नंबर कस्या इत्यास विशाल, तो जवाब है साबरमत्या नद्या इत्यासः विशालः। 8 नंबर उष्ट स्वभावेन कीदृशः अस्ति, तो जवाब है उष्ट स्वभावेन वक्र अस्ति। 9 नंबर कस्य पुच्छं वक्रम अस्ति, तो जवाब है कुक्कुरस्य पुच्छं वक्रम अस्ति। 10 नंबर कस्य स्वामी भक्ति प्रचलिता, तो जवाब है कुक्कुरस्य स्वामी भक्ति प्रचलिता। 11 नंबर विमानम केन मार्गेण चलति, तो जवाब है विमानम आकाश मार्गे चलति। 12 नंबर कः संगणकम चालयति, तो जवाब है यश संगणकम चालयति। 13 नंबर का गौरवशालिनी अस्ति, तो जवाब है माता गुर्जरी गौरवशालिनी अस्ति। 14 नंबर पृथिव्यां कानि त्रीणि रत्नानि वर्तन्ते, तो जवाब है पृथिव्यां जलम अन्नम सुभाषितम रत्नानि वर्तन्ते। 15 नंबर जना शीतकस्य उपयोगम कथम कुर्वन्ति, तो जवाब है जना शीतकस्य कंबलानम उपयोगम कुर्वन्ति। 16 नंबर अस्मिन् विज्ञानयुगे अत्र तत्र सर्वत्र वयं किं पश्यामः, तो जवाब है अस्मिन् विज्ञानयुगे अत्र तत्र सर्वत्र वयं विज्ञानस्य चमत्कारां पश्यामः। 17 नंबर संगणकेन विविधानि कार्याणि कथं भवन्ति, तो जवाब है संगणकेन विविधानि कार्याणि सरलतया शीघ्रं च भवन्ति। जो मित्रों तमने आ विडियो गमे तो विडियो लाइक करो, कमेंट करो, शेर करो और चैनल ने सब्सक्राइब करो।